इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा। प्रथमम् मुख्याः वार्ताः। वित्तमन्त्री निर्मला सीतारामन् अद्य एनडीए इत्येतस्य प्रशासनस्य प्रथमं पूर्ण वित्त संकल्पना पत्रम् उपस्थापितवती। उक्तवती च अनया नूतन संरचनया मध्यमवर्गस्य कृते करः न्यूनः भविष्यति, तेषां पार्श्वे अधिकं धनम् अवशिष्टं भविष्यति। वित्तमन्त्रिणा उद्घोषितं यत् अधुना 12 लक्षरूप्यकाणि आयपर्यन्तं करस्तरः शून्यं भविष्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना उदीरितं यत् नवीनम् आयव्ययपत्रकं 25-2000तः 26 सत्रं यावत् देशस्य 40+ कोटि भारतीयानाम् आकांक्षाणां प्रपूर्तेः आश्वासनं प्रदर्शयति। राष्ट्रपतिः द्रौपदी मुर्मुः अद्य नवदिल्ल्याः भारत मण्डपम् इत्यत्र अस्य वर्षस्य विश्व पुस्तक मेलकस्य उद्घाटनं कृतवती। अपि च हॉकी इंडिया लीग इति स्पर्धायाः अन्त्यचक्रे अद्य हैदराबाद तूफान्स् इत्येतत् दलं श्राची राढ बंगाल टाइगर्स दलं सम्मुखीकरिष्यति। इदानीं वार्ताः विस्तरेण। वित्तमन्त्री निर्मला सीतारामन् अद्य एनडीए इत्येतस्य प्रशासनस्य प्रथमं पूर्ण वित्त संकल्पना पत्रम् उपस्थापितवती। लोकसभायां वित्तमन्त्रिणा उद्घोषितं यत् अधुना 12 लक्षरूप्यकाणि आयपर्यन्तं करस्तरः शून्यं भविष्यति। एषा नूतन करग्रहण व्यवस्थायां नूतन आयकरस्तरान् अपि प्रावर्तयत्। There will be no income tax payable up to income of 12 lakh rupees. In the new tax regime, I propose to revise tax rate structures as follows. 0 to 4 lakh rupees nil, 4 to 8 lakh rupees 5%, 8 to 12 lakh rupees 10%, 12 to 16 lakh rupees 15%, 16 to 20 lakh rupees 20%, 20 to 24 lakh rupees 25%, and above 24 lakh rupees 30%. असौ उक्तवती यत् अनया नूतन संरचनया मध्यमवर्गस्य कृते करः न्यूनः भविष्यति, तेषां पार्श्वे अधिकं धनम् अवशिष्टं भविष्यति। वरिष्ठ नागरिकेभ्यः ऋणवृद्धौ कर व्यवकलनस्य सीमा 50,000 द्विगुणितं कृत्वा 1 लक्षं यावत् कृता। वित्तमन्त्रिणा राज्यैः सह सहभागितायां कृषिक्षेत्राय एकः कार्यक्रमः प्रधानमन्त्री धन धान्य कृषि योजना इत्येषः उद्घोषितः। असौ उक्तवती यत् वर्तमान योजनानाम् अभिसरणेन सह अयं कार्यक्रमः 100 जनपदानां न्यूनोत्पादकता सस्य विविधीकरणं च व्याप्तं करिष्यति। वित्तमन्त्रिणा निर्मला सीतारामन् इत्यनया उद्घोषितं यत् 5 लक्ष महिलानाम् अनुसूचित जातीनाम् अनुसूचित जनजातीनां प्रथम उद्यमशीलाभ्यः एका नूतन योजना आरप्स्यते। अनया योजनया आगामि 5 वर्षावधौ 2 कोटि रूप्यकाणि यावत् सावधि ऋणं प्रदास्यते। प्रधानमन्त्रिणा नरेन्द्रमोदिना उदीरितं यत् आयव्ययपत्रकं 25-2000तः 26 सत्रं देशस्य 40+ कोटि भारतीयानाम् आकांक्षाणां प्रपूर्तेः आश्वासनं प्रदर्शयति। आयव्ययपत्रकात् परं सन्देशपुटके तेन प्रोक्तं यत् एषा भारतस्य प्रगतौ महत्वपूर्णा विकासयात्रा भविष्यति। मोदी उक्तवान् यत् एतत् आयव्ययपत्रकं प्रत्येकं भारतीयस्य स्वप्नान् प्रपूरयिष्यति। हमने कई सेक्टर्स युवाओं के लिए खोल दिए। ये बजट एक फोर्स मल्टीप्लायर है। ये बजट सेविंग्स को बढ़ाएगा,
इन्वेस्टमेंट को बढ़ाएगा, कंजम्पशन को बढ़ाएगा और ग्रोथ को भी तेजी से बढ़ाएगा। श्री मोदी एतद् अपि उक्तवान् यत् आय व्ययपत्रकेण देशस्य मध्यवर्तिनः जनाः लाभान्विताः भविष्यन्ति। 12 लक्ष कोटि रूप्यकाणि यावत् आयवन्तः जनाः करात् बहिः सन्ति। अनेन कृषि क्षेत्रं, ग्रामीण अर्थव्यवस्था इत्यादयश्च सशक्ताः भविष्यन्ति। बजट में किसानों के लिए जो घोषणा हुई है वो कृषि क्षेत्र और समूची ग्रामीण अर्थव्यवस्था में नई क्रांति का आधार बनेगी। पीएम धन धान्य कृषि योजना के तहत 100 जिलों में सिंचाई और इंफ्रास्ट्रक्चर का डेवलपमेंट होगा। किसान क्रेडिट कार्ड की लिमिट 5 लाख तक होने से उन्हें ज्यादा मदद मिलेगी। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। समम् एव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिः पदासीना द्रौपदी मुर्मुः उक्तवती यत् पुस्तकानां पठनं न केवलम् अभिरुचिः अपितु परिवर्तनशीलः अनुभवः अस्ति। अद्य अपराह्ने नवदिल्ल्याः भारत मण्डपम् इत्यत्र अस्य वर्षस्य विश्व पुस्तक मेलकस्य उद्घाटनं कुर्वती राष्ट्रपतिः मुर्मुः उक्तवती यत् विभिन्नानां भाषाणां, संस्कृतीनां च पुस्तकानां पठनेन क्षेत्राणां, समुदायानां च मध्ये सेतोः निर्माणं भवति। राष्ट्रपतिः बालानां कृते पुस्तकानां निर्माणाय, तस्य प्रचाराय च विशिष्टं महत्वं प्रदातुं सर्वेभ्यः प्रार्थयत्। असौ उक्तवती यत् अस्मिन् वर्षे मेलकस्य विषयः गत 75 वर्षेषु गणराज्यरूपेण भारतस्य यात्रां प्रकाशयति। नवदिवसीय मेलके अस्मिन् फ्रांस, अर्जेंटीना, स्पेन, कोलंबिया, अबुधाबी, कतर इत्येतान् देशान् समेत्य 50 अधिक देशाः भागं भजन्ति। मेलके प्रायः 200 प्रकाशकाः, 100 वक्तारश्च भागं गृह्णन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य भारतीय तटरक्षक बलस्य स्थापनायाः दिवसस्यावसरे तटरक्षक बलस्य वीरतायाः, समर्पणस्य, निरन्तरं सतर्कतायाश्च प्रशंसाम् अकरोत्। इस्राएल हमासयोः गजा युद्धविरामस्यावसरे अद्य चतुर्थं वारं बद्धानां विपरिणामः भवति। हमासस्य पक्षतः 3 इस्राएलस्य बद्धानां विमोचनं भविष्यति। अपि च इस्राएलः 80+ निगृहीतान् विमोक्ष्यति। हॉकी इंडिया लीग इति स्पर्धायाः अन्त्यचक्रे अद्य हैदराबाद तूफान्स् इत्येतत् दलं रांची राड बंगाल टाइगर्स दलं सम्मुखीकरिष्यति। भारतस्य तेजस शिरसे यः फ्रांसे यूरोपियन आउटडोर चैम्पियनशिप इति स्पर्धा श्रृंखलायां पुरुषाणां 60 मीटर परिमिते अवरुद्ध धावने अर्थात् हर्डल्स इति स्पर्धायां रजतं पदकम् अधिगतवान्। सः 6.14 क्षणेन सह नवीनं राष्ट्रियम् अभिलेखं रचितवान्। प्रियाः श्रोतारः, संस्कृत जगता सम्बद्धैः विभिन्नैः क्रियाकलापैः संबलितस्य संस्कृत साप्ताहिकी इति विशिष्ट कार्यक्रमस्य प्रसारणम् आकाशवाण्याः FM गोल्ड प्रवाहिकातः श्वः मध्याह्ने 1:30 भविष्यति। कृपया अवश्यमेव शृण्वन्तु। अन्ते पुनरेकवारं मुख्यवार्ताः। वित्तमन्त्री निर्मला सीतारामन् अद्य NDA इत्येतस्य प्रशासनस्य प्रथमं पूर्ण वित्त संकल्पनापत्रम् उपस्थापितवती। उक्तवती च अनया नूतन संरचनया मध्यमवर्गस्य कृते करः न्यूनः भविष्यति। वित्तमन्त्रिणा उद्घोषितं यत् अधुना 12 लक्ष रूप्यकाणि आयपर्यन्तं करस्तरः शून्यं भविष्यति। प्रधानमन्त्रिणा नरेन्द्र मोदिना उदीरितं यत् नवीनम् आयव्ययपत्रकं देशस्य 40+ कोटि भारतीयानाम् आकांक्षाणां प्रपूर्तेः आश्वासनं प्रदर्शयति इति वार्ताः।